वृद्ध धातोः कर्तरि विधिलिङ्लकारे आत्मनेपदे रूपाणि। वृद्ध धातोः कर्तरि विधिलिङ्लकारे आत्मनेपदे रूपाणि। वर्धेत वर्धेत वर्धेयाताम् वर्धेयाताम् वर्धेरन् वर्धेरन् वर्धेथाः वर्धेथाः वर्धेयाथाम् वर्धेयाथाम् वर्धेध्वम् वर्धेध्वम् वर्धेय वर्धेय वर्धेवहि वर्धेवहि वर्धेमहि वर्धेमहि वर्धेत वर्धेयाताम् वर्धेरन् वर्धेत वर्धेयाताम् वर्धेरन् वर्धेत वर्धेयाताम् वर्धेरन् वर्धेथाः वर्धेयाथाम् वर्धेध्वम् वर्धेथाः वर्धेयाथाम् वर्धेध्वम् वर्धेथाः वर्धेयाथाम् वर्धेध्वम् वर्धेय वर्धेवहि वर्धेमहि वर्धेय वर्धेवहि वर्धेमहि वर्धेय वर्धेवहि वर्धेमहि वर्धेत वर्धेयाताम् वर्धेरन् वर्धेथाः वर्धेयाथाम् वर्धेध्वम् वर्धेत वर्धेयाताम् वर्धेरन् वर्धेथाः वर्धेयाथाम् वर्धेध्वम् वर्धेत वर्धेयाताम् वर्धेरन् वर्धेथाः वर्धेयाथाम् वर्धेध्वम् वर्धेय वर्धेवहि वर्धेमहि वर्धेय वर्धेवहि वर्धेमहि वर्धेय वर्धेवहि वर्धेमहि वर्धेत वर्धेयाताम् वर्धेरन् वर्धेथाः वर्धेयाथाम् वर्धेध्वम् वर्धेय वर्धेवहि वर्धेमहि वर्धेत वर्धेयाताम् वर्धेरन् वर्धेथाः वर्धेयाथाम् वर्धेध्वम् वर्धेय वर्धेवहि वर्धेमहि वर्धेत वर्धेयाताम् वर्धेरन् वर्धेथाः वर्धेयाथाम् वर्धेध्वम् वर्धेय वर्धेवहि वर्धेमहि